नमश्चण्डिकायै ऋषिरुवाच इत्याकर्ण्यपचो देव्यासदोतोमर्षपूरितः समाचष्टसमागम्य दैत्यराजाय दे विस्तरात् तस्य दोतस्य तद्वाक्यमाकर्ण्या सुररार्ततः धूम्रलोचनम् ते धूम्रलोचनाशुत्वं ससैन्यपरिवारितः तामानयबलात् दुष्टां केशाकरक्षणविह्वलां तत्परित्राणदः कश्चिद्यदिवोत्तिष्ठते परः स हन्तव्योमरो वापि यक्षो गन्धर्व एव वा ऋषिर्वाच तेनाज्ञप्तस्ततः शीघ्रं सदैत्यो धूम्रलोचनः वृतःषष्ट्या सहस्राणामसुराणां धृतं ययौ सदृष्ट्वा तां ततो देवीं तु तुहिनाचलसंस्थिताम् जगादोच्चैः प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत्प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षणविह्वलाम् देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान् नयसि मामेवं ततः किं ते करोम्यहम् ऋषिरुवाच इत्युक्त सोऽभ्यधा वत्ता मसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्मसा चकाराम्बिका तदा अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववर्षसायकैस्तीक्ष्णैस्तथाशक्तिपरश्वधैः ततोधुतशटः कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्याः स्ववाहनः कांश्चित्करप्रहारेण दैत्यानास्येन चापराम् आक्रान्त्या चाधरेणान्यान् जघान समहासुराम् केषाञ्चित्पाटयामास नखैः कोष्ठानिकेसरी तथातलप्रहारेण शिरांसि कृतवान् पृथग् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे धृतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्यावाहनेनातिकोऽपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च क्षयितं देवी केसरिणा ततः चुगोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यता तस्यामतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिका स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवीमाहात्म्ये षष्ठः श्रीजगदम्बार्पणमस्तु